ॐ श्री परमात्मने नमः। अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः। श्रीभगवानुवाच, मय्या सत्तमना पार्थ योगैः जन्मदाश्रयः असंशयं समक्रमं यथा ज्ञायसि तच्छृणु। ज्ञायन्तेऽहं स विज्ञानम् इदौ वक्ष्यसमेक्ष वक्ष्याम्यशेषतः यज्ञाद्वानेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये, यततामपि सिद्धानां कश्चिन्मा वेति तत्त्वतः। भूमिराहो नलो वायुः अहं मनो बुद्धिरेव च अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधा। अपरे यमितस्तन् तान्त्यं प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो यदिदं धारयते जगत्। एतद्योनीति भूतानि सर्वाणीत्युपधारयन् अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। परतरन्यः ज्ञात किञ्चिन्दस्ति धनञ्जय, मया मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः, प्रणवः सर्ववेदेषु शब्दखे पौरुषं मृषु। पुण्यो पृथिव्यां तेजश्चाश्मिभिः सौ जीवनं सर्वभूतेषु तपश्चाश्मि तपस्विषु। बीजं मा सर्वभूतानां विद्धि पार्थसनातनं। बुद्धिर्बुद्धमतामस्मि तेजस्तेजस्विनाहम्। बलं बलविताच्चाहं कामरागविवर्जितं। धर्माविरुद्धभूतस्तु भूतशु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावाः राजस्तस्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वां वहन्तेषु ते महि त्रिभिर्गुणमयीर्भावा भावैः। एभिः सर्वमिदं जगत् नोऽपि तन्नापि जानाति मामेभ्यः परमव्ययम्। दैवी एषा गुणमयी मम मायादुरत्यया मामेव ये प्रपद्यन्ते मायामेकान्तरन्ति ते। नमान् दुष्कृतिमो मूढाः प्रपद्यन्ते नराधमाः। मायया प्रभृते ज्ञानाः आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिमोऽर्जुन। आर्तो जिज्ञासुरार्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्तः एक
विशिष्यते प्रियो विज्ञानिनो त्यार्थम् अहम् सच्च मम प्रियः उत्थारा सर्व एवैति ज्ञानी त्वात्मैकमेव मतम् आश्रितस्सति युक्तात्मा मामेवानुत्तमं गतिम् बहुनां जन्म मन्ते ज्ञानवान् मां प्रपद्यते वासुदेवस्स सर्वमिति स महात्मा सुदुर्लभः कामे स्थैर्वृतज्ञानाः प्रपतन्येन देवताः तन्तन्नियम् ममास्थाय प्रकृतिया नियत स्वया यो यान् तनुक्ताः श्रद्धयार्चितुमिच्छति तस्य तस्याचलं श्रद्धां तामेव विद्ध धाम्यहं सतया श्रद्धया युक्तः तस्यार्धनमीहते लभते सच्चतः कामान् मय्येव विहितान् हितान् अन्तवन्तफलं तेषां तद्भवत्यल्पमेधसां देवान् देवयज्ञो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तो व्यक्तमापन्नम् मन्यन्ते माम बुद्धयः परं भावं मजानन्तः मामुपव्यय मनुत्तमम् नाहं प्रकाश सर्वस्य योगमाया समाहृतः मूर्खोऽयं नाहि जानाति लोको मामज्ज मव्ययम् वेदाहं समितीतानि वर्तमानानि चार्जुन भविष्यामि च भूतानि मां तु वेदन कश्चन एषा द्वेषसमस्तेन वण्डमोहेन भारत सर्वभूतानि सम्मोहम् सर्गे यान्ति परन्तप एषां त्वां गतं पापं जनानां पुण्यकर्मणां न त्वन्दमोहनिर्मुक्ताः भजन्ते मां हृदाः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये देवम् तद्विदुः कृष्णम् आध्यातं कर्म चाखिलं साधिभूताधिदैवं साधि यज्ञां च ये विदुः प्रयाणकालेऽपि च ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः ॐ श्रीपरमात्मने नमः अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगः अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तमम् अधिभूतं च किं भूतम् अधिदैवं किमुच्यते अधियज्ञपत्रोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं
నియోసి నియతాత్మహి శ్రీ భగవానువాచ అక్షరం పర అక్షరం బ్రహ్మ బ్రహ్మ పరమం స్వభావ్యాత్మ ఉచ్యతే భూత భావ భావోద్భవకర నిసర్గ కర్మ సన్నిహిత అభిభూతం శరో భావో భావ పురుషశ్చాది దైవతం అధియజ్ఞోహమేవాత్ర దేహే దేహభృతాంబర అంతకాలే చ మామేవ స్మరణముక్తాకలేశ్వరం యః పశ్యతి సతమద్భావః యాంతి న్యత్ర సంశయః యయ్యో పాపి స్మరద్భావం త్యజయంత్యంతఃకళేబరం కాంతమేవేతి కౌంతేయ సదా తద్భావభావితః తస్మాత్ సర్వేషు కాలేషు మాన్ మాన్ మాం మాం నుస్మరన్ యుక్త చ మయ్యా పితః మనోబుద్ధిః మామే వైష్యః సమస్య మా అభ్యాస యోగయుక్త తేన చేతసా నాయకామిన పరమం పురుషం దివ్యం యాంతి యాతి పార్థాను చింతయన్ కవీం పురాణం మనుషాసితారం అనోరణీయం సమగ్రమే త్రయః సర్వస్య ధాతారం చిత్తరూపం ఆదిత్యవర్ణం తమసః పరస్తాన్ ప్రయాణకాలే మనసాచలేన భక్త్యా యుక్తో యోగఫలేన చైవ యువో మధే ప్రాణమావేశ సమ్యక్ సతం పరం పురుష ముపైతి దివ్యం యదక్షర్వో వేదవిదో విదంతి విశంతి యత్యతావు పీతరాగాః యదిష్ఛంతో బ్రహ్మచర్య చర్యం చరంతి తత్తే పదం సంగ్రహే వక్త్రవస్య సర్వద్వారాణి సంయమ్య మనోవృత్తి నిరుద్ధ్య చ మూర్ధ్యాఖ్యాన్ కాయాత్మన ప్రాణం ఆస్తితో యోగదా ధారణాం ఓమిత్యోక్షరక్షరం బ్రహ్మ వ్యాకరణ్ మామనుస్మరణ్ యః ప్రత్యేజు త్యజ దేహం స యాతి పరమాం గతిం అనన్య చేతః సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః మామే పై పేత్య పునర్జన్మం దుఃఖ దుఃఖాలయ మక్షాశ్వతం నానుపంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః ఆ బ్రహ్మ భువనారూపాః పునరావర్తినోర్జున మామోపేతతు కౌంతేయ పునర్జన్మ న విద్యతే శస్త్రాయుగ పర్యంతం అహర్యత
ब्रह्मणो विदुः रात्रियुग सहस्रांताम् ते तो रात्रिविदो जनाः अव्यक्त व्यक्तः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवा व्यक्ति संयते भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशपार्थ प्रभवच्च परागमे परस्तस्मासु भावो न्योगत्यो जक्ता सनातनः यशः सर्वेषु भूतेषु नाभ्यस्तु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य परपार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततम् यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्तिकं कालं पक्ष्यामि भरतर्षभ अग्निर्ज्योतिर्ग्रहशुक्लं षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः भूमेरा रात्रिस्तथा कृष्ण षण्मासा दक्षिणायणं तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गति एते जगत्तः शाश्वते मते एकाया यान्त्यनावृत्तिम् आत्मन्ये वर्तते पुनः नैते पार्थ जानन् योगी पश्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुना वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रतिष्ठितम् अद्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः ॐ श्रीपरमात्मने नमः अथ नवमोऽध्यायः राजविद्या राजगुह्ययोगः श्रीभगवानुवाच इदं ते कुह्यतमं प्रवक्ष्याम्यनुसूयवे ज्ञानौ विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजज्ञं पवित्रं विदमुत्तमम् प्रत्यक्ष्वा गमन धर्म्यं सुसुखं कर्तुमव्ययम् श्रद्धादानः पुरुषः धर्मस्यास्य परन्तप अप्राप्यमान् निवर्तन्ते मृत्युसंसारवर्त्मणि
maya tat tamidam sarvam jagat devyakta mutina matsani sarva bhutani nachahan teshvi vasitah nachi nachamas matsani bhutani pashyan me yogamaishwaram bhutapinna cha bhutastah ma mata ma bhutabhavanah yathakasha stito nityam vayu sarvatra bhumaham tatha sarvani bhutani masthani tyupadharayan sarva bhutani kaunteya prakrutinyanti mamikam kalpakshe punastani kalpadau visrujamyaham prakrutim swamavastavya visrujami punah punah bhutagramamimam prasnam avaksham prakrute vashad nacha mandani karmani nibhadnanti dhananjaya udasina padasinam asaktanteshu karmasu maya chakshena prakrutihi sunyate sacharacharam hetunanena kaunteya jagat parivartate avajananti mamudhaha manushina tanu maashritam paramam bhavam majan nantaha mamabhutam maheshwaram mokhasya mokhakarmanah mokhajnana vichetasah rakshasi masurin chaiva prakrutim mohini shrita mahatmanastu mam partha devim prakrutim shrita bhajan bhajan jnan nanyaman sah nya nya bhakutatimavyayam satatam kirti yanto mam tastan yat yat antash tascha druda pritah namas namas yan tascha mam patyah nitya yukta upasate jnana yajnena cha yanye yajanto mam upasate ekatvena prithakvena bahudha vishvato mukham aham kartur aham yajnah vacha amaham shadam mantro amaham me vajyam aham renaham hutam पिताहमस्य जगतः माता धाता पितामहः वैद्यं पवित्र ॐ आदः दीक्षासां यजुर्वेव च गतिर्भर्ता प्रभुः साक्षी निवासशरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजम् yayam tamabhaktam tamab yasmahavarsham nikrna mutyasrujamyache amritanchaiva mrityuscha tadatsacham hamarjuna traivedhyamam somapaputapapah यज्ञेरिष्ट्वा स्वर्गतिं प्रार्थयन्ते
पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते भक्ता स्वर्गलोकौ विशालम् क्षीणे पुण्यमर्तुलोकौ विशन्ति एवं त्रयी धर्ममनो प्रपन्नाः गतागतिं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगमेष्वौ वहाम्यहम् यते नान्यं देवता तः यजन्ति श्रद्धया श्रद्धावान्वितः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् अहं हि सर्वयज्ञानं भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत् तत्तेनाश्यस्य वन्दिते यन्ति देवव्रता देवान् पितुं ज्ञान्ति पितृव्रताः भूतानि यान्ति यान्ति मध्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्ति प्रहतस्वम् अश्नामि प्रत्यतान्म मनः यत करोषि यत् यत्तश्नासि युजहौसि ददाक्षि यत् यत् पश्यसि कौन्तेय तत्कुरु स्वां स्वां दर्पणं शुभाशुभफलैरैवं मोक्ष्यसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मां पैषिष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारः भक्ति मम नन्यथा सदु साधुरेव मन्तव्यः समज्ञाव विस्थितो हि सः क्षिप्रं भवति धर्मात्मा साश्वच्छन्ति निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति माहि पार्थ पार्थ पार्श्वत्यः येऽपि पापयो नयः श्री श्रीयो वैश्यास्तथा शुद्धाः तेऽपि यान्ति परां गतिं किं पुनः ब्रह्मा न पुण्याः भक्ता राजश्रयस्तथा अनित्यस्तं सुखल्लोकम् इमम् इमं प्राप्य भजस्व माम् मन्मनाभावपद्मद्भक्तः मध्याजी मां नमस्कुरु मामे वैश्यस्य युक् वै वै
दशानां मकरश्चास्मि शोको मास्मि जाह्नवी सर्गानां मासे दन्ताश्च मध्यं चैवामहर्जुन अध्यात्म विद्या विद्यानां पातः प्रवर्धतामहम् अक्षराणां मकरो चतस्मि वन्दे सा मा सिकाय च सिकश्च च अहमेवाह्यस कालः धाता हौ विश्वतो मुखः मृत्युः सर्वसः चाहम् उद्भवश्च भविष्यताम् एते श्री वाच नारीणां स्मृतिमेवाद्युतिश्रमा रहत्सां तथा साम्नां गायत्री छन्दसा महं मासानां मार्गशीर्षोऽहं कृतानां कुसुमो कुसुमाकरः द्युतिं छलयतामस्मि तेजस्तेजस्मि नामहं यशोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं कृषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामस्मत्स्यपो व्यासः कवीनां मुषीणां कविः दण्डोत्तमः यतामस्मि नीतिर्मस्मि जिगीर्षितां मौनं चैवास्मि गुह्यानाम् ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तद अमर्जुन न तदस्ति विना यास्त मया भूतं चराचरं नान्दोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तु देश तः विभूतिविस्तरो मया यत्तद्विभूति सत्त्वस्त्वं श्रीमद्भूति च मे वया तत्तदेवात्वगच्छत्वं मम ते जोश सम्भवः अथवा बहु मे नैतेन किं ज्ञान्ते तवार्जुन पृष्ठाख्य अहं मिदं कृत्स्नम् एकमेषं स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः ॐ श्रीपरमात्मने नमः अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः अर्जुन उवाच मदनुग्राह्य परमम् उद्यमध्यात्मसंहितम् यत्तद्यो तव वत्सेन महो मोहोयां विपतो मम भवाद्यो हि भूतानां श्रुतो विस्तरशो मया कमलपत्राक्ष महात्म्यमपि चाव्ययम्
एवमत्तत्यथार्थत्वम् आत्मानं परमेश्वरं द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तमम् मन्यसे यदि तच्छक्यम् मया द्रष्टुं मते प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमुद्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशो शस्त्रशः नानाविधानि दिव्यानि कृतीनि च पश्य दिव्यान् स सुपुत्रान् अश्विनो मरुतस्तथा पूर्वाणि पश्यान् चरत्याणि भारत इहैकस्तं जगत्कृष्णं पश्याद सचराचरं मम देवे पुराकेश यत्यान्यत् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव क्ष चक्षुषा दिव्यं दधामि ते चक्षुः प्राप्स्पश्यत् मे योगमेश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमेश्वरम् अनेकवस्त्रनयनम् अनेकाभूतदर्शनम् अनेकदिव्याभरणम् दिव्यैनिङ्कार्युगम् दिव्यमाल्यामहरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमनम् दिव्यम् नन्दौ विश्वतो मुखम् दिवि सर्वसहस्रस्य भवेदयुगपतुस्थितः यदि भासत्सुदृशि स्याद्यात् भासत्यात् महात्मनः तत्रेकस्थं जगत् कृष्णं प्रतिभक्तमने कदा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः स विष्मया पृष्टः पृष्ट रोमाधनञ्जय प्रणमय शिरसा देवं कृताञ्जलिप्रभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहि सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माशमीशं कमलमस्तनास्तम् ऋषींश सर्वानुरङ्गांश दिव्यान् अनेकभावोदरवक्त्र नेत्रम् पश्यामि त्वां सर्वतोऽनन्तरूपम् नानन्दमे मध्ययन् च पुनस्तवादिम् पश्यामि विश्वेश्वर विश्वरूपम् किरीटिनं गदिनं चक्रणिं च तेजो राशिं सर्वतो विक्रमन्तम् पश्यामि तां दुर्निरीक्ष्यन् समन्त्या तिक्तान्न लार्घ्युतिमप्रमेयम् त्वमक्षरं परमो वेदितव्यं त्वमस्य
विश्वस्य परं निधानम् त्वमव्यशः शाश्वतो धर्मगुप्ता सनास्वनम् पुरुषो मतो मे अनाभिमध्यात्मन्त वीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तहुताशवस्त्रं स्वतेजसा विश्वमिदं तपन्तम् या वा पृथ्वीयोर्दिदमन्तरं व्याप्तं त्वयेतेन दिवश्च सर्वाः दृष्ट्वा तभूतं रूपमुखं तवेतं लोकत्रयं प्रव्यस्थितं महात्मन् अमीहि त्वां सुरसङ्गा विशन्ति केचित् दर्विता प्राणजलियो गृणन्ति स्वस्ति क्विक्त्वा त्यक्त्वा महर्षि सिद्धसङ्गाः स्तुन्वन्ति त्वां स्थितुचित् पुष्कलाभिः रुद्रातिथ्या वासवो ये च साध्या विश्वौष्णु मरुतश्चोष्मपाश्चाः गन्धर्वयक्षा सुरसिद्धसङ्गाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्र नेत्रम् महाबाहो बहु बाहुरुपादं बहूदरं बहुद्रं शाकरालं दृष्ट्वा लोका प्रव्यथिताहं नभस् स्पृशन् दीप्तमनेकवर्णं यापन्तनन् दीप्तविशालनेत्रं दृष्ट्वा हि त्वं प्रव्यथितास्तरन्तरात्मा धृतिं न विन्दामि शमन् न विष्णु द्रंष्टाकरालानि च ते मुखानि दृष्ट्वैव काला नलसन्निभानि ईशो न जाने न लभे न शर्म प्रसीदीवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहे पावनिकालसङ्गैः भीष्मोश्च द्रोणश्च सूतपुत्रस्तथासौ सहास्मदीरैरपि योध्यमुखैः वस्त्राणि ते वरमणा मना माना विशन्ति द्रष्टा द्रंष्ट्रा करालानि भयानकानि ते द्विभग्ना दर्शनान्तरूपेषु सन्दृश्यन्ते चार्मुनीतैर्तु मातैः यथा नदीनां बहुवः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामी नरलोकवीराः विशन्ति वक्त्राणि दिवि ज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय संबुद्धवेगाः तथैव नाशाय विशन्ति लोका त
पुरस्तात्
दत्त पुस्तस्ते नमोऽस्तुते ते सर्वत एव सर्व अनंत वीर्यामित विक्रमस्तम सर्वं नमो नमः समाप्नोषि नमो ततोऽस्ति सर्वः सखेति मत्वा प्रसवं यदुत्तम हे कृष्ण हे यादव हे सखेति अजानता महिमानन्दवेदं मया प्रमादात् प्रणयेन वापी यच्चापिह सार्थमस्कृतोऽसि विहारसैयासनभोजनेषु एकोऽर्थवाक्यच्युततमस्मक्ष्यं क्षामये त्वामहं प्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूजस्य गुरुर्ब्रवीयान् न तत्स्वमोऽस्वत्कृद्धिकत्पुत्रोऽस्म्यत् लोकत्रयाप्यप्रीतकृतम प्रभावान् तस्मात् प्रणम्य प्रणिदाय कायं प्रसादये त्वां महषि महमीशं मीयम् पित्तेव पुत्रस्य सुखेव सुकुन्युः प्रियस्प्रिया या रहसि देव सोढुम् अदृष्ट्वपूर्वं कृतिशोऽस्ति दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शस देव रूपं प्रसिद्धदेवेश जगन्निवास किरीटिनं गदिनं च चक्रिहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपं चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मय्या प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितात्मां योगा तेजोमयं विश्वमनन्तमूर्तं यन्मे त्वदन्येन न दृष्ट्वपूर्वं न वेदयज्ञाय नैर्न दानैः न च क्रियाभिन्नतपोभिर्न गृहीः एव रूपशक्य अहं लोके द्रष्टुं त्वदेन कुरु प्रवीर माते व्यथा मा च विमूढभावः दृष्ट्वा रूपं घोरमीदमे ममेदं व्यापेतप्रीतमना पुनस्त्वं तदेव मे रूपमिदं प्रपश्य अर्जुन सञ्जय उवाच इत्यर्जुनो वासुदेवस्य
चेतसाम् मय्येवं मनः आर्थस्व मयि बुद्धिर्निवेश्यस नवसिद्ध्यस्य मय्येव उद्भवन्न संशयः अथ चित्तं समाधूतं न शक्नोषि मयि स्थिरम् अभ्यास योगेन ततः मामिच्छाप्तुं धनञ्जय अभ्यासो यां समर्थोऽसि मतः कर्म परमो भव मदर्थव्यपि कर्माणि पूर्वं सिद्धं सिद्धं व्याससि अथेत्थव्य शक्तोऽसि कर्तुं मूर्ध्योगमाश्रितः सर्वकर्मफलत्यागं यत्तात्मवान् श्रेयो हि विज्ञानं भास्यात् ज्ञानाध्यानौ विशिष्यते ज्ञानात् कर्मफलत्यागी त्याग शान्ति नन्तरम् अद्वेष्टो सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखं सुखमक्षमी सन्तुष्ट सततयोगी यतात्मा दृढनिश्चयः मय्यर्पितं मनोबुद्धिः यो मद्भक्तः स मे प्रियः यस्मिन्नो द्वे चितो लोकः लोक लोकान् नो नो द्विजतो जयः हर्षामर्ष भयो ते मुक्तः स च सत्सय स च मे प्रियः अनपेक्ष सुचिदर्शः उदासीनो कवत् कथव्यर्थः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न विष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमन्यः स मे प्रियः समोऽसौ मित्रे च तथा मानापमानयोः शीतोष्णः सुखदुःखेषु समक्षम् विवर्जितः तुल्यनिन्दासु स्थितु मौनी सन्तुष्टो येन कच्चित् अनन्तेक स्थिरमस्ति भक्तिमान् मे प्रियो नरः ये तु धर्मामृतम् इदम् योक्तं पर्युपासते श्रद्धा ध्यानमत्परः भक्तोऽसीति मे प्रियः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे योगो नाम द्वादशोऽध्यायः।